त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः शुभ्रैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् कोटिकन्यमहादानां तिलपर्वतकोटया काञ्चनं शैलदानेन एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्या एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वरा नक्तं ह्यो श्यामदेवेश एकबिल्वं शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहितकृतं तदा तटाकादी च सन्तानम् एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रं च आयुधशिवपूजनं कृतं नाम सहस्रेणि एकबिल्वं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपनसर्वाङ्गाम् एकबिल्वं शिवार्पणम् सालग्रामेषु विप्राणं तटाकं दशकूपयोः यज्ञकोटिसहस्रस्य एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्यमहादानाम् एकबिल्वं शिवार्पणम् बिल्वानिदर्शनं पुण्यं स्पर्शनं पापनाशनम् अथवा वदनं चैव सप्तजन्मं च भूपतिः सहस्रवेदपाठेषु ब्रह्मस्थापनमुच्यते अनेकव्रतकोटीनाम् एकबिल्वं शिवार्पणम् अन्नदानसहस्रेश सहस्रोपनयनं तदा अनेकजन्मपापानि एकबिल्वं शिवार्पणम् बिल्वाष्टकमिदः पुण्यं यः पठे शिवसन्निधौ शिवलोकमवाप्नोति एकबिल्वं शिवार्पणम्।